तस्येन पवित्रेण वदो सूर्यस्य रश्मिभिः विश्वसोम वृष्टियं भवाजे शतंगते दधिक्रावन्नाकारिजं जिष्णोरसस्य वाजनः सर्वनामसागरतो शुक्रावदिद्योत्रचेतेनोतिः देवापस्वितोत्मनः तत्सिद्रेण पवित्रेण वदो सूर्यस्य रश्मिभिः मधुवादायते पुष्णोत्पत्तिः मधुवादायते मधु मधुक्षरन्ते सिन्धवः मा धीर्णः सन्तोषधीर्मधुरक्तः मधुरजः मधुज्योरस्तुनः मधुवान्नो वनस्पतिर्मधुभागमस्तु सूर्यः मा दीर्घावो भवन्तुनः स्वादुपवस्वाः दिव्याय जन्मने स्वादुरिन्द्रायः सुवेदनान्महे स्वादुमित्राय वरुणाय वायवे बृहस्पतये मधुभागमदाभ्यः या प्रणीर्यावल ఇంకా బయట ఉన్నారు రమణ ఓం యా ప్రణీర్యావల పుష్పాయాస్త పుష్పిణిః బృహస్పతిః ప్రసూతాస్థానో మంజంత గుమ్మసః సైరత్నాన్ కాశదే సువాద విదావః సంభాగం చిత్రమేమహే ఓం సహ రత్నస్నానం సమర్పయామి ఆభ్యాజః సుసమేతుతే విశ్వతస్సోమ వృష్టియం భవావాజ శతంగతే దధిక్రావన్నో ఆకాశం విష్ణోరస్తః సూర్యస్య రశ్మిభిః ఓం మధువాతారుత जोरस्तुनः मधुवान्नो वनस्पतिर्मधुभागमस्तु सूर्यः मा दीर्घावो भवन्तुनः वर्णाय वाजवे बृहस्पतये मधुभागमदाभ्यः या सवितामगः संभागं चित्रमेमहे रसमेतते विश्वतस्सोम वृष्टियं भवावाजस्य संगते तदिक्रावन्नो आकाशं जिष्णोरश्वस्य वाजनः सर्वविनोमकाकरतो सिन्धवः मा धीर्णः सन्तोषते मधुरक्तमुदोषते मधुमत्पादितकुम्भजः मधुस्मदां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गलां तयोसंस्मरणार्थं पुंसां सर्वतो जयमङ्गलम् ओम अतः पंचामृतम् आप्यायः सुसमेतते विश्वतस्सोमवृष्टियं भवावाजस्य संगते दधिक्रावन्नाकाशं जिष्णोरस्तस्य वाजनः सर्वव्यामुखाकरतो प्राण आजोगं सीता ऋषतः शुक्रमसिः ज्योतिरसिः तेजोसिः देवावस्त्ववितोत्पन्नः तच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः मधुवातारुतायते मधु मधुक्षरन्ते सिन्धवः मा धीर्णः सन्तोषते मधुनक्तमुदोषते मधुमत्पार्थिवकुम्भजः मधुज्योरस्तुनः पिताः मधुमान्नः वनस्पतिर्मधुभागमस्तु सूर्यः मा दीर्घावो भवन्तुनः सुवादवितामकः संभागं चित्रमेमहे इति रत्नस्नानं समर्पयामि नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णुदेवाय मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः अर्जुनाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः श्री गुरुभ्यो नमः श्री महागणपते नमः श्री दुर्गा भवानी नमः देवरो दुर्गा भवानी माता की जय जगन्नाथ महाराज की जय जय गणेश भगवान की जय ఈ గోత్రంలో పేరు అనుకుంటున్నారా ఈ గోత్రము నీ ఇంటి పేరు నీ పేరు అసలు పేరు మనసులో కూడా అనుకోండి ఓం సహ అజమోటి సమృద్ధోస్తు ఓం వక్రతుండ మహాకాయ శ్రీ గురుదేవ హరి దేవ సర్వకార్య
प्राणायाम श्री शोभकुराम संवत्सरे उत्तरायणे नैऋतो भागमासे शुक्लपक्षे अध्यायितो चतुर्थ्यां शुक्लवासरावादस्तो चतुर्दश्यां शुक्लो वासरावादस्तो मध्यवासरे भृगुवासरे शिववासरे शिवनक्षत्रे शिवयोगे शिवकरणः एवं गुणः विशेषणः विशिष्टायां शुभदितो अस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य सह कुटुम्बस्य अंगनरणि अस्माकं सह कुटुंबानां क्षेम स्थैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री दुर्गा भवानी वार्षिक उत्सव पद्धत्वेन यथा शक्ति गणपति गौरी नवग्रह अष्टदिक्पालक पूजनंच स्वस्ति पुण्याः वाचनंच दुर्गा भवानी पापम्म देवी अभिषेक पंचामृत अभिषेकनंच दुर्गा भवानी देवी होमनंच यज्ञंच यथाशक्ति करिष्ये वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्व कार्येषु सर्वदा आदित्याय च सोमाय मंगलाय बुधाय च गुरुः शुक्रः शनि राहु केतवे नमः चतुर्भुजे चंद्र गणावतंसे कुशोन्मदे कुंकुम रागशोणे पुण्ड्रेक्षु आशाकुश पुष्पबाणः हस्ते नमस्ते दिगदेक माता सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते देवो दुर्गा भवानी माता की जय। ओम नमः सरस्वती